मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अत्र इदुदुपदस्य च प्रत्ययस्य इति सूत्रे निष्प्रत्यूहम् आविष्कृतं दुष्कृतम् अप्रत्ययस्य किम् अग्निः करोति वायुः करोति एतावत्पर्यन्तं पाठः सञ्जातः। इदानीम् अत्र वक्ति एकादेशशास्त्रनिमित्तस्य न शत्वम्। अत्र शास्त्रीयविषयः कश्चन उच्यते। अत्र मातुः कृपा इत्यस्ति। मातुः कृपा इत्यत्र विद्यमानविसर्गस्य इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण शत्वं भवति वा इति प्रश्नः। प्रथमं तत्र तस्य प्रक्रियां पश्यामः। मातुः कृपा इत्यत्र मातुः इति रूपं कथं जातम् इति पश्यामः। तत्र मातृशब्दः मातृ भ्रातृ धातृ एते सर्वे अपि ऋकारान्तशब्दाः वर्तन्ते। तत्र भ्रातृ इति शब्दः अपि एवं रीत्या एव भवति। मातृशब्दः कथं भवति तद्वदेव। तथा च इदं भ्रातृशब्दं वा स्वीकरोतु मातृशब्दं वा स्वीकरोतु। अत्र भ्रातृशब्दं स्वीकुर्मः। भ्रातृशब्दस्य पञ्चमी एकवचने ङसि इति प्रत्ययः भवति। तदा अनुबन्धलोपे अस् इति शिष्यते। अस् इति शिष्यते। तथा च तदा भ्रातृ अस् इत्यवस्थायां तत्र किञ्चित् सूत्रम् आगच्छति। ऋत उत् इति सूत्रं। तत् सूत्रं कथयति भ्रातृ इत्यत्र विद्यमान ऋकारस्य एवं अस् इत्यत्र अस्प्रत्यय अवयव अकारस्य च स्थाने अर्थात् पूर्वपरयोः स्थाने इत्यर्थः एकादेशः एषः। तथा च पूर्वपरयोः स्थाने एकमात्राकालिकः उकारः एकादेशः भवति। तथा च एकादेशः भवति चेत् तदा किं भवति? अस् इत्यत्र अकारः गच्छति, मातृ इत्यत्र ऋकारः गच्छति, एवञ्च तत्र किं भवति? उकारः आगच्छति। उकारः कस्य स्थाने भवति? ऋकारस्थाने भवति। ऋकारस्थाने। तथा च ऋकारस्थाने भवति चेत् तत्स्थाने अर्थात् यः अण् ऋकारस्थाने भवति सः उरण्रपरः इति सूत्रेण रपरः सन्नेव प्रवर्तते। तथा च किं भवति तदा? उर् इत्यागच्छति। तथा च मातुर् स् इति भवति। तत्र अस् इत्यत्र सकारः तथैव वर्तते। तथा च मातुर् स् इति भवति। मातुर् स् इत्यवस्थायां तत्र सकारस्य रात्सस्य इति वक्ष्यमाणसूत्रेण अग्रे आगच्छति तत् सूत्रं। रात्सस्य इति वक्ष्यमाणसूत्रेण सकारलोपः भवति। तथा च तदा किं भवति? मातुर् इति भवति, भ्रातुर् इति भवति। तथा च भ्रातुर् इत्यवस्थायां तत्र रेफस्य करवसानयोः विसर्जनीयः इति विसर्गे कृते तदा किं भवति? भ्रातुः इति भवति। एवं मातुः इति भवति। तथा च मातुः इति रूपं सिद्धं भवति। अत्र विसर्गः उकार उपदः वर्तते। उकार उपदः एवमेव प्रत्ययावयवभिन्नश्च वर्तते। तथा च प्रत्ययावयवभिन्नः उकार उपदः रेपः वर्तते इति कृत्वा अर्थात् रेपः अर्थात् अत्र प्रत्ययावयवभिन्नः उकारोपदः वर्तते विसर्गः। अतः इदुदुपदस्य च प्रत्ययस्य इत्यनेन षत्वं भवेत्। तत् कथं न भवति वा इति पृच्छति। तत्र षत्वं भवेत् इत्युक्ते मातुः कृपा इत्यस्ति। अत्र भवति खलु षत्वम् इति प्रश्ने तत्र दीक्षितमहोदयः वदति एकादेशशास्त्रनिमित्तकस्य न षत्वम् इति।
ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಸ್ಯ ಅರ್ಥಾತ್ ಏಕಾದೇಶಶಾಸ್ತ್ರಂ ನಿಮಿತ್ತಂ ಯಸ್ಯ ಸಹ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಃ ಕಃ ಸಹ ವಿಸರ್ಗಃ ಇತ್ಯರ್ಥಃ ತತ್ಸ್ಥಾನೆ ಶತ್ವಂ ನ ಭವತಿ ಇತಿ ಕುತಃ ಇತ್ಯುಕ್ತೆ ಏಕಾದೇಶಶಾಸ್ತ್ರಸಂಪನ್ನರೇಪಸ್ಥಾನಕತ್ವೇನ ವಿಸರ್ಜನೀಯಸ್ಯ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕತ್ವಂ ಬೋಧ್ಯಂ ತತ್ರ ಅತ್ರ ಏಕಾದೇಶಶಾಸ್ತ್ರ ಸಂಪನ್ನಸ್ಯ ಏಕಾದೇಶಶಾಸ್ತ್ರೇಣ ಸಂಪನ್ನಃ ಏಕಾದೇಶಶಾಸ್ತ್ರಸಂಪನ್ನಃ ಏಕಾದೇಶಶಾಸ್ತ್ರಸಂಪನ್ನಶ್ಚಾಸೌ ರೇಪಃ ತಾದೃಶರೇಪಃ ವರ್ತತೆ ಸಹ ರೇಪಃ ಏಕಾದೇಶಶಾಸ್ತ್ರಸಂಪನ್ನಃ ರೇಪಃ ತಸ್ಯ ವಿಸರ್ಗಃ ವರ್ತತೆ ತಥಾ ಚ ತಸ್ಮಿನ್ ವಿಷಯೇ ಶತ್ವಂ ನ ಭವತಿ ಇತಿ ಕಥಯತಿ ಅತಃ ಮಾತುಃ ಇತ್ಯತ್ರ ಏಕಾದೇಶಃ ಕೃತಃ ವರ್ತತೆ ಋಕಾರಸ್ಯ ಏವಂ ಉಕಾರಸ್ಯ ಚ ಏಕಾದೇಶಃ ಕೃತಃ ವರ್ತತೆ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಸ್ಯ ಅತ್ರ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಃ ವರ್ತತೆ ವಿಸರ್ಗಃ ಅತಃ ತಸ್ಯ ಸ್ಥಾನೆ ಶತ್ವಂ ನ ಭವತಿ ಇತಿ ಅತ್ರ ಪೃಚ್ಛತಿ ಭೋಃ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಸ್ಯ ವಿಸರ್ಗಸ್ಯ ಶತ್ವಂ ನ ಭವತಿ ಇತ್ಯತ್ರ ಕಿಂ ಪ್ರಮಾಣಂ ಏತತ್ತು ಏತದ್ವಾಕ್ಯಂ ತಾವತ್ತು ಭಟ್ಟೋಜಿದೀಕ್ಷಿತಮಹೋದಯೇನ ಉಕ್ತಂ ವರ್ತತೆ ತತ್ ಕಥಂ ಪ್ರಮಾಣಂ ಭವತಿ ತಸ್ಮಿನ್ ವಿಷಯ ಪ್ರಮಾಣಂ ವಾ ಕಿಂ ಭವತಿ ಇತಿ ಪ್ರಶ್ನೆ ಅತ್ರ ಉಚ್ಯತೆ ಕಸ್ಕಾದಿಗಣೆ ಭ್ರಾತುಷ್ಪುತ್ರ ಇತ್ಯಸ್ಯ ಪಾಠಾತ್ ಇತಿ ಕಸ್ಕಾದಿಷು ಭ್ರಾತುಷ್ಪುತ್ರ ಶಬ್ದಸ್ಯ ಪಾಠಾತ್ ಇತಿ ಬಹು ಪಶ್ಯತು ತತ್ರ ಕಸ್ಕಾದಿಗಣೆ ಕಸ್ಕಾದಿಷು ಚ ಇತಿ ಸೂತ್ರೆ ಯದ್ಯಪಿ ಕಸ್ಕಾದಿಗಣೆ ಕಿಂ ಕೃತವಂತಃ ಕಸ್ಕಾದಿಷು ಅಕಾರಾತ್ ಪರಸ್ಯ ಸತ್ವಂ ಇಣಪರಸ್ಯ ತದ್ಭಿನ್ನಸ್ಯ ತು ಶತ್ವಂ ಇತ್ಯುಕ್ತವಂತಃ ತತ್ರ ಸರ್ಪಿಷ್ಕುಂಡಿಕಾ ಇತ್ಯಾದಿ ಉದಾಹರಣಂ ದತ್ತಂ ತತ್ರೈವ ಭ್ರಾತುಷ್ಪುತ್ರ ಇತ್ಯಸ್ಯಾಪಿ ಪಾಠಃ ಕೃತಃ ವರ್ತತೆ ಕಸ್ಕಾದಿಗಣೆ ಶತ್ವವಿಧಾನಾರ್ಥಂ ಅಸ್ಯ ಶಬ್ದಸ್ಯ ಪಾಠಃ ಕೃತಃ ವರ್ತತೆ ಯದಿ ಏಕಾದೇಶಶಾಸ್ತ್ರನಿಮಿತ್ತಕಸ್ಯಾಪಿ ವಿಸರ್ಗಸ್ಯ ಶತ್ವಂ ಭವತಿ ಚೇತ್ ಸತ್ವಂ ಸ್ವೀಕ್ರಿಯತೆ ಚೇತ್ ತದಾ ಏತೇನೈವ ಸೂತ್ರೇಣ ಅರ್ಥಾತ್ ಇದುದುಪದಸ್ಯ ಚ ಪ್ರತ್ಯಯಸ್ಯ ಇತಿ ಸೂತ್ರೇಣೈವ ಭ್ರಾತುಷ್ಪುತ್ರ ಇತ್ಯತ್ರಾಪಿ ಶತ್ವಂ ಭವಿತುಂ ಶಕ್ನೋತಿ ತದರ್ಥಂ ಅರ್ಥಾತ್ ಶತ್ವಾರ್ಥಂ ಕಸ್ಕಾದಿಗಣೆ ಪಾಠಃ ಕಥಂ ಕ್ರಿಯತೆ ತತ್ರ ವ್ಯರ್ಥಃ ಏವ ಭವತಿ ತಥಾ ಚ ವ್ಯರ್ಥಂ ಸತ್ ಕಂಚಿದರ್ಥಂ ಜ್ಞಾಪಯತಿ ಇತಿ ನಿಯಮಾನುಸಾರೇಣ ಕಿಂ ಜ್ಞಾಪಯತಿ ತತ್ರ ಪಾಠಃ ವ್ಯರ್ಥಃ ಕುತಃ ಯದಿ ಇದುದಪದಸ್ಯ ಚ ಪ್ರತ್ಯಯಸ್ಯ ಇತಿ ಸೂತ್ರೇಣೈವ ಭವತಿ ಚೇತ್ ತದಾ ತತ್ರ ವ್ಯರ್ಥಃ ಭವತಿ ವ್ಯರ್ಥಂ ಸತ್ ಕಂಚಿದರ್ಥಂ ಜ್ಞಾಪಯತಿ किमर्थं कम् अर्थं ज्ञापयति इति पृष्टे तत्र वदति कस्कादिषु भ्रातुष्पुत्रशब्दस्य पाठात् तेन इह न अर्थात् एकादेशशास्त्रनिमित्तकस्य शत्वं न इति ज्ञापयति कस्कादिगणे शत्वार्थः कृतः भ्रातुष्पुत्रशब्दपाठः व्यर्थः भवति व्यर्थः सन् ज्ञापयति एकादेशशास्त्रनिमित्तकस्य विसर्गस्य शत्वं न भवति इति अतः मातुः कृपा इत्यत्र इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण शत्वं न भवति इत्यभिप्रायः अवगतं वा अनन्तरं किं वर्तते मुहुसप्रतिषेधो वक्तव्यः मुहुसः प्रतिषेधः इति मुहुसः कस्कादिगणे पाठितः अस्ति इति कारणात् अत्र भ्रातुष्पुत्रस्य इति रूपं सिद्धं यथा तथैव मातुष्कृपा इति कथं न सिद्धम् इति न ज्ञातम् इदानीं भ्रातुष्पुत्र इति शब्दः वर्तते भ्रातुष्पुत्र इत्यत्र भ्रातुः इति यथा रूपं सिद्धं तद्वदेव मातुः इत्यत्रापि रूपं सिद्धं वर्तते एवं वा
तथा च यदि मातुः कृपा इत्यत्रापि षत्वं भवति चेत् एवं भ्रातुः पुत्रः इत्यत्रापि षत्वं भवति चेत् अनेन सूत्रेण तदा षत्वविधानार्थं कस्कादिगणे पाठः कृतः भ्रातुष्पुत्र इति पाठः तत्र वर्तते कस्कादिगणे। परन्तु अनेनैव सूत्रेण षत्वं भवति चेत् तत्र किमर्थं पाठः करणीयः? तस्मिन् मध्ये अस्य शब्दस्य प्रवेशः एव मास्तु इति। तत्र परन्तु तस्मिन् मध्ये महर्षिपाणिनिः कृतवान्। तस्मिन् गणे कस्कादिगणे तावत् भ्रातुष्पुत्र इति शब्दस्य स्वरूपं स्वीकृतवान् तत्र। परन्तु अनेन सूत्रेण भवति चेत् किमर्थं तत्र स्वीकृतवान्? अनेन ज्ञायते भोः एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति अनेन सूत्रेण इदुदुपदस्य इति सूत्रेण। अतः तत्र किं कृतवान्? भ्रातुष्पुत्र इति शब्दस्य गणे पाठः कृतवान्। अतः भ्रातुष्पुत्र इति शब्दस्यैव तत्र गणे पाठः वर्तते, न तु मातुः कृपा इति। अतः भ्रातुष्पुत्र इत्यत्र तस्मिन् गणे पाठात् तत्र षत्वं भवति, परन्तु मातुः कृपा इत्यत्र एकादेशशास्त्रनिमित्तं वर्तते, अतः अत्र षत्वं न भवति इत्यभिप्रायः। अवगतं वा? अनन्तरं मुहुसप्रतिषेधः इति। मुहुसः यदि मुहुस् इत्यत्रापि भवति मुहुः कामा इति। मुहुसः प्रतिषेधः। मुहुः इति तावत् अव्ययं वर्तते, तत्र विद्यमानविसर्गः अप्रत्ययस्य विसर्गः वर्तते, अतः तत्रापि षत्वं स्यात्। कुतः? उकारोपदत्वात्। परन्तु तत्र प्रतिषेधः इत्युक्तत्वात् तत्र न भवति। मुहुः कामा इत्येव, अर्थात् तत्र विसर्जनीयस्य सः इति विसर्गः प्राप्तः, तं बाधित्वा तत्र कुप्पौ कप्पौ च इति सूत्रेण जिह्वामूलीयं भवति, चाद्विसर्गः इत्यभिप्रायः। अनन्तरं सूत्रं तिरसोऽन्यतरस्याम् इत्यस्ति। तिरसः अन्यतरस्याम् इति। तिरसः इति शब्दस्य सकारस्य स्थाने यः विसर्गः तस्य विकल्पेन सत्वं भवति कुप्वोः परयोः इति बोधयति इदं सूत्रं। तेन तिरस्कर्ता इत्यादि प्रयोगाणां सिद्धिः भवति। अस्मिन् सूत्रे तिरसः इति षष्ट्यन्तं पदं वर्तते। यः कोऽपि वदति वा तत्र विद्यमान अन्यतरस्याम् इति पदम्, अन्यतरस्याम् इति पदं वर्तते, कस्यां विभक्तौ वर्तते इति वक्तुं शक्यते वा? यः कोऽपि वदति वा? सप्तमी विभक्तौ, सप्तम्यां वर्तते इति। कृष्णः कृष्णः किं वदति? सप्तमी इति षष्ठी इति वा? किं षष्ठी वा? मानसमहोदय भवान्? सप्तमी एव, सप्तमी एव इति वा? तत्र सर्वत्रापि अर्थात् अनेकेषु सूत्रेषु अन्यतरस्याम् इति पदम् आगच्छति, अनेकेषु सूत्रेषु आगच्छति। तत्र स्मारयामि अहम्, अन्यतरस्याम् इति विकल्पवाची अव्ययपदं वर्तते, न सप्तम्यन्तपदम्, अव्ययपदं वर्तते। सर्वत्र अनेकेषु सूत्रेषु आगच्छति अन्यतरस्यां, जयोः अन्यतरस्याम् इत्यादि सूत्रेष्वपि आगतम्। अतः अत्र स्मारितवान् तावदेव। अन्यतरस्याम् इति कापि विभक्तिः न, तत्र अन्यतरस्याम् इति विकल्पवाची अव्ययपदं वर्तते तत्। अवगतं वा? एवं अन्यतरस्याम् इत्यवस्थायां तत्र सप्तमी इति भ्रमः जायते, अतः तादृश भ्रमं निवारयितुम् एव अहम् उक्तवान्, पृष्ट्वा उक्तवान्, सर्वत्रापि न विस्मर्तव्यम्। एवञ्च अत्र विसर्जनीयस्य सः इति
विसर्जनीयस्य इति अनुवृत्तिः भवति। एवं कुप्पोः कप्पौ च इति तत्र कुप्पोः इत्यनुवर्तते। एवं सोपदादौ इति सः इति च अनुवर्तते। तथा च इणशः इति सूत्रात् तत्र इणः इति तु न अनुवर्तते। इणः इति नानुवर्तते। कुतः? थिरस् इत्यत्र इणः एव अभावात्। अतः तथा च अत्र किं भवति इदानीं सूत्रस्य एवमर्थः भवति थिरसः विसर्गस्य सः वा स्यात् कुप्पोः परयोः इति। सः वा स्यात् विकल्पेन सकारः भवति। थिरः कार तिरस्कारः इत्यत्र थिरः इति तिरस् इत्यत्र विद्यमान तिरस् इति अव्ययं। तथा च तत्र सकारस्य रुत्वं भवति। रुत्वादनन्तरं तिरर् इत्यवस्थायां विसर्गः भवति करवसानयोः इति। तथा च तत्र तिरः करोति इत्यवस्थायां तिरः कर्ता इत्यवस्थायां तत्र किं भवति? अनेन सूत्रेण सत्वं भवति चेत् तिरस्कर्ता इति रूपं भवति। अत्र एकः प्रश्नः, तत्र तिरोन्तर्दधौ इति तिरोन्तर्धौ इति सूत्रं वर्तते किञ्चित्। तिरोन्तर्धौ इति तिरोन्तर्धौ इति सूत्रेण अन्तर्ध इत्यर्थे तिरस् इति शब्दस्य गतिसंज्ञा भवति। तिरस् इति शब्दस्य कदा गतिसंज्ञा भवति इत्युक्ते तिरः इदानीं तत्र बालादर्शादिपाठेषु आगच्छति। सः तिरोदधे इति। तिरोदधे इत्यस्य कः अभिप्रायः? अन्तर्धानम् अभवत् इत्यभिप्रायः। अर्थात् तत्र देवरु बन्धु मायवादनु इति वदन्ति खलु, तथा अन्तर्दधौ इत्यभिप्रायः तस्य। तिरोदधे इत्यस्य अन्तर्दधौ अर्थात् तिरस् इति अव्ययस्य गतिसंज्ञा वर्तते। कदा? अन्तर्धौ इत्यर्थे। अन्तर्धौ इत्यर्थे अन्तर्धानार्थक तिरस् शब्दस्य गतिसंज्ञा वर्तते। अत्रापि किम्? अत्र अर्थात् अत्र गतिग्रहणम् अत्र अनुवर्तते न वा इति प्रश्नः। अनुवर्तते न वा इति चेत् अत्र नानुवर्तते, पराभवे तिरस्कार शब्दप्रयोगात् इत्यभिप्राय। अर्थात् तिरस्कारार्थे एव अत्र तिरः इति प्रयोगः कृतः वर्तते। अर्थात् अत्र यदि गतिग्रहणम् अत्र अनुवर्तेत चेत् तदा अन्तर्धिरूपे अर्थे एव सत्वं भविष्यति, न अन्यत्र इति सूत्रार्थः सम्पद्येत। तेन पराभवार्थकस्य तिरस्कारशब्दस्य साधुत्वं साधयितुं नार्हति। किन्तु अन्तर्देः अर्थे एव अर्थात् अन्तर्देः अर्थे एव तिरस्कारशब्दप्रयोगे एव तत्र सत्वं भवति इत्यर्थः स्यात्। परन्तु न तथा। अत्र तु गतिभिन्नार्थके गतिसंज्ञा भिन्ने तिरस् इति शब्दस्य तिरस्कर्ता इत्यस्य कः अर्थः? तिरस्कर्ता इत्यस्य तिरस्कारं करोति अयम् इत्यर्थः। अतः अत्र अन्तर्धौ इत्यर्थः न स्वीकृतः वर्तते। अतः तत्र अन्तर्धौ इति भिन्नार्थे एव अर्थात् पराभवे अर्थे एव तिरस्कारशब्दस्य तिरस् इति विद्यमानरेफस्य विसर्गस्य सत्वं भवति इत्यभिप्रायः। अवगतं वा? यत् प्रश्नः वर्तते वा? सोपदादौ आम् तत्र सोपदादौ इत्यत्र तावत् अपदादौ इत्युक्तवन्तः। अपदादौ इत्यस्य परे प्रत्ययः भवितव्यः। पाशकल्पककाम्येषु इति वाच्यम् इति तत्र अन्य एव विषयः वर्तते। अत्र तु अन्य एव विषयः। एवं खलु, अपवादः भवति चेत् एकस्मिन्नेव विषये यदि भवति तदा अस्य अवकाशः नास्ति चेत् तदा अपवादः भवति। एवं वा? अनन्तरं विद्यते सूत्रं
किमिति द्विस्त्रिचतुरिति कृत्वोर्ते इति द्विस्त्रिचतुरिति कृत्वोर्ते द्विस्त्रिचतुः इति कृत्वोर्ते इति त्रिपदात्मकं सूत्रं वर्तते। अत्र विसर्गस्थाने विकल्पेन षत्वं विधीयते। षत्वविधानार्थम् इदं सूत्रं प्रणीतं वर्तते। अत्र द्विस्त्रिचतुः इति अविभक्तिकः निर्देशः वर्तते। इति अव्ययपदं वर्तते। कृत्वोर्थे इति सप्तम्यन्तं पदं वर्तते। इत्येवं पदच्छेदः अत्र बोध्यः। अत्र समासस्तु एवं भवति। द्विस्त्रिचतुः इत्यत्र द्विश्च त्रिश्च चतुश्च एतेषां समाहारः द्विस्त्रिचतुः इति भवति। कृत्वोर्थे इत्यस्य कृत्वसः अर्थः कृत्वोर्थः, कृत्वसः अर्थः कृत्वोर्थः, तस्मिन् कृत्वोर्थे इति षष्ठी तत्पुरुषसमासः अत्र बोध्यम्। अस्मिन् सूत्रे कृत्वोर्थः इत्यनेन, कृत्वोर्थः इत्यस्य कः अर्थः इत्युक्ते अग्रे किञ्चित् अर्थात् तद्धितप्रकरणे किञ्चित् सूत्रम् आगच्छति। क्रियाभ्याम् आवृत्तिगणने कृत्वसुच इति। क्रियाभ्याम् आवृत्तिगणने कृत्वसुच इति सूत्रेण अत्र कृत्वसुच इति प्रत्ययः क्रियते। कृत्वसुच इति प्रत्ययः अर्थात् कृत्वसुच इति प्रत्ययः कदा भवति इत्युक्ते क्रियाभ्याम् आवृत्तिगणने। क्रियाभ्याम् आवृत्तिगणने इत्युक्ते इदानीम् उदाहरणं दास्याम्यहम्। इदानीम् अयमेकः छात्रः वर्तते। इदानीम् एकः छात्रः प्रातःकाले सः उत्तिष्ठति। उत्थाय रात्रिपर्यन्तं किं करोति सः इत्युक्ते अध्ययनं करोति, भोजनं करोति, एवमेवं करोति इति, क्रीडामपि क्रीडति इत्यादि। तथा च तत्र एवं करोति इत्यवस्थायाम् अहं पृच्छामि तदा, भोः अध्ययनं करोति, भोजनं करोति इत्युक्तवन्तः, भोजनं कतिवारं करोति इति पृच्छामि। भोजनं कतिवारं करोति इत्युक्ते श्वः एकवारं करोति, अनन्तरं मध्याह्ने करोति, सायन्ने करोति, अनन्तरं सन्ध्यावन्दनानन्तरं करोति, रात्रावपि करोति इति। तथा च आहत्य कतिवारं 5 वारं कृतवान् इति भोजनरूपक्रियां पञ्चदा गणनं क्रियते। तत्र 5 वारं गणनं क्रियते। तथा च 5 वारगणने तावत् तत्र किं भवति, 5 शब्दात् कृत्वसुच इति कश्चन प्रत्ययः विधीयते। कृत्वसुच इति तथा च किं भवति, तदा रूपम् एवं भवति, पञ्चकृत्वः भोजनं करोति इति। पञ्चकृत्वः भोजनं अर्थात् पञ्चकृत्वः इत्यस्य 5दा भोजनं करोति इत्यभिप्रायः। अवगतं वा? एतादृशशब्दः तावत् तत्र तत्र आगतः एव भवतां नवकृत्वः इत्यस्ति खलु। एवं तथा च पञ्चकृत्वः इति कृत्वसुचि इति प्रत्ययः भवति तत्र। तथा च तत्र कृत्वसुच इति प्रत्ययः भवति। परन्तु अत्र कृत्वसुच इति प्रत्ययः भवति, परन्तु तत्र किं करोतु, पञ्चशब्दादनन्तरं विद्यमान संख्यावाचकशब्दात् कृत्वसुच इति प्रत्ययः भवति। परन्तु तत्र 2, 3, 4 इति शब्दात् केवलं सुच इति प्रत्ययः भवति। सुच इति अर्थात् सुच इत्येव प्रत्ययः विधीयते तत्र, कृत्वसुच इति न। 2, 3, 4 इति शब्दाभ्याम् इति शब्दानां कृते केवलं सुच इति प्रत्ययः। कस्मिन् अर्थे? कृत्वोर्थे एव केवलं सुच प्रत्ययः भवति। तदा द्विशब्दात् सुच इति प्रत्ययः भवति चेत् किं भवति तदा? द्विसुच। सुच इत्यत्र चकारः लोपः भवति, सकारोत्तर उकारः उच्चारणार्थः। तथा च किं भवति तत्र? द्विस् इत्यवस्थायां सकारस्य रुत्वम् एवं विसर्गः भवति चेत् द्विः इति रूपं सम्पद्यते। एवं त्रिः इत्यपि रूपं।
चतुर् इत्यत्रापि चतुर्शब्दात् सुच् प्रत्ययः भवति अनन्तरं सुचि इत्यत्र सकारः शिष्यते रात्सस्य इति सकारस्य लोपे अनन्तरं चतुर् इत्यत्र विद्यमानस्य रेपस्य विसर्गः चतुः इति भवति इत्यभिप्रायः अवगतं वा तथा च तत्र अनेन सूत्रेण इदानीं सुचः इत्येव लघुसूत्रं वर्तते तत्र सुचः इति सूत्रेण तत्र सुच् प्रत्ययः भवति कृत्वोर्थे तथा च द्विः करोति कतिवारं करोति कर्म इति चेत् तत्र द्विः करोति अर्थात् भोजनं कतिवारं करोति पञ्चकृत्वः करोति परन्तु अध्ययनं कतिवारं करोति द्विवारमेव करोति इति अतः द्विः करोति इति तत्र पञ्चकृत्वः इति यथा कृत्व इति कृत्वसुच् प्रत्ययः भवति तथा न भवति अत्र द्विकृत्व इति न भवति किन्तु द्विः करोति इति भोजनं तु पञ्चदा करोति परन्तु अध्ययनं द्विवारमेव करोति तथा च तत्र एवं रूपं भवति तत्र द्विः करोति इत्यवस्थायाम् अनेन सूत्रेण कृत्वोर्थे वर्तमानानां येषां विसर्गस्य शकारः वा स्यात् वा इति तावत् पूर्वसूत्रेण तिरसोऽन्यतरस्याम् इति सूत्रेण वा इत्यनुवर्तते तथा च वा स्यात् कुप्वोः परयोः इति अतः द्विः करोति इत्यवस्थायां किं भवति शकारः भवति चेत् द्विष्करोति इति रूपं यदा तु तत्र षत्वं न भवति विकल्प इत्युक्तत्वात् तदा किं भवति द्विः इत्यत्र विद्यमान विसर्गस्य विसर्जनीयस्य सः इति सत्वं प्राप्तं तद्बाधित्वा तत्र किं भवति कुप्वो कप्पौ च इति सूत्रेण जिह्वामूलीयं भवति तथा च द्विः करोति चाद्विसर्गः विसर्गः अपि भवति इत्यर्थः इत्यादि रूपाणि भवन्ति अत्र पृच्छति कृत्वोर्थे किं चतुष्कपालः इति अहं पूर्वं पाठितवान् किमित्युक्ते सम्भवव्यभिचाराभ्यां स्याद्विशेषणमर्थवत् इति कश्चन नियमः वर्तते विशेषणाभ्यां सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इति आर्यन् महोदय स्मरति इति मन्ये अहम् एवं भो आर्यन् स्मरति खलु नियमं स्मरति खलु अस्य अयम् अभिप्रायः वर्तते सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इत्यस्य तर्कशास्त्रे यूयं पठितवन्तः इति मन्ये तर्कशास्त्रे एवं कथयति विशेषणानां सार्थक्यं कदा भवति इत्युक्ते विशेषणानां सार्थक्यं तावत् अन्यस्य व्यावृत्तिः यदा भवति तदा एव तत्र विशेषणस्य सार्थक्यं भवति इति अर्थात् अतिव्याप्तिः वा अव्याप्तिः वा भवति चेत् तदा तत्र तन्निवारणार्थम् एव किं क्रियते तत्र विशेषणं दीयते इदानीं केवलं गन्धवत्वं पृथिव्याः लक्षणम् इति वदामः चेत् तदा किं भवति गन्धवत्वं पुष्पसंयोगात् जलेपि वर्तते इति कृत्वा तत्र अतिव्याप्तिः इति तदा तद्निवारणाय किं करोति भवान् समवायसम्बन्धेन गन्धवत्वम् इति तत्र वदति तथा च समवायसम्बन्धावच्छिन्न गन्धनिष्ठाधेयतानिरूपित अधिकरणतावत्वम् इति यदि वदामः तत्र संयोगसम्बन्धेन तत्र गन्धस्य सत्त्वेपि संयोगसम्बन्धेन अर्थात् परम्परासम्बन्धेन अर्थात् तत्र संयुक्तसमवायसम्बन्धेन तथा च समवायसम्बन्धेन पृथिव्यां पुष्पे वर्तते तत्संयोगः जले वर्तते इति कृत्वा संयुक्तसमवायसम्बन्धेन तत्र वर्तते इति तत्र वदति तत्र समवायसम्बन्धेन नास्ति साक्षात् सम्बन्धेन नास्ति इति विशेषणं दीयते चेत् तदा किं भवति तत्र निवारणं भवति अर्थात् सम्भवव्यभिचाराभ्याम् अर्थात् यत्र विशेषणस्य सार्थक्यं तदा एव भवति तदा व्यभिचारनिवारणं भवति चेदेव तत्र विशेषणं दातव्यम् अन्यथा न दातव्यम् अतः व्यर्थं भवति इति एवम् अभिप्रायः अतः अत्रापि यदि द्विः करोति इत्यत्र सूत्रे कथं निर्दिष्टं वर्तते द्विस्त्रिचतुरिति कृत्वोर्थे इति
अत्र द्विः इति विसर्गसहितनिर्देशः एव कृतः वर्तते। विसर्गविशिष्टद्विशब्दः तत्र। यद्यपि द्विशब्दः इदानीं एरडु इति वाचकशब्दः तत्र किं भवति, रूपं किं भवति? द्विशब्दस्य प्रथमाविभक्तौ रूपं किं भवति? द्वौ इति भवति, न तु द्विः इति भवति। त्रिशब्दस्य कथं भवति? त्रयः इति। चतुर्शब्दस्य चतुरः इति न, चत्वारः इति। चतुरः इत्युक्ते चत्वारः इति भवति। तथा च द्विः इति रूपं तावत् न भवत्येव अत्र। द्विः इति रूपं न भवति एव तत्र। तथा च द्विः इति रूपं कदा भवति इत्युक्ते द्विः इति रूपं यदा सुच् प्रत्ययः भवति तदा एव भवितुं शक्नोति। एवं खलु? सुच् प्रत्यये सत्येव द्विः इति रूपं भवति, अन्यथा न भवति द्विः इति रूपं। तथा च अत्र सूत्रे द्विः त्रिः चतुः इति तावत् तत्र सुच् प्रत्ययान्तविशिष्टः एव तत्र वर्तते। तथा च सुच् प्रत्ययविशिष्टः द्वि इत्यादि शब्दाः वर्तन्ते चेत् तत्र कृत्वोर्थे एव सुच् प्रत्ययः भवति। एवं खलु? कृत्वोर्थे एव सुच् प्रत्ययः भवति चेत् तर्हि सूत्रम् एवमेव अलम्, अर्थात् द्विस्त्रिचतुरिति इत्येव सूत्रमलं। कृत्वोर्थे इति किमर्थं दातव्यं? कृत्वोर्थे इति यदि विशेषणं दातव्यं चेत् अन्यस्मिन् अर्थे अपि यदि द्विः इति शब्दः भवति चेत् तत्रापि षत्वं स्यात्। तन्निवारणार्थं विशेषणं तावत् अतिव्याप्तिनिवारणार्थं खलु तत्र दातव्यं, परन्तु तन्निवारणम् इत्युक्ते तत्र निवारणार्थम् अन्यः शब्दः नास्ति, अन्यस्मिन् अर्थे नास्त्येव। अतः कृत्वोर्थे इति किमर्थं दातव्यं? प्रश्नः अवगतः वा? तथा च तदेव पृच्छति तत्र कृत्वोर्थे किम् इति। तत्र वक्ति चतुष्कपालः इति। चतुष्कपालः भोः भवदुक्तरीत्या अत्र एवं द्विः त्रिः इति अनयोः शब्दयोः नास्ति समस्या, परन्तु चतुर्शब्दस्य समस्या वर्तते। कुतः इत्युक्ते चतुः इति तावत् न केवलं कृत्वोर्थे एव एतादृशरूपं भवति, अन्यस्मिन् अर्थे अपि, अर्थात् संख्यार्थे अपि तत्र एवं रूपं भवति इत्यभिप्रायः। तत् कथम् इत्युक्ते चतुष्कपालम् इत्यस्ति, तत्र समासः एवं भवति चतुर्षु कपालेषु संस्कृतं भक्षाः इत्यर्थे चतुष्कपालम् इति भवति। कपालम् इत्युक्ते कडायि मध्ये तत्र भक्षाः कृताः वर्तते। चतुर्षु कपालेषु संस्कृतं भक्षाः चतुष्कपालम् इति कथ्यते। तत्र चतुष्कपालम् इत्यत्र चतुर् इत्यस्ति, तत्र समासे तावत् विभक्तिलोपादिकं भवति, चतुर् इत्येव शिष्यते। तत्र चतुर्कपालम् इत्यत्र चतुर् इत्यत्र विसर्गः आगच्छति करवसानयोः इति। अनन्तरं तावत् तत्र किं भवति, इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण तत्र षत्वं भवति, चतुष्कपालम् इति रूपं भवति। अन्यथा यदि अत्र चतुष्कपालः इत्यत्र तावत् कृत्वोर्थे नास्ति चतुर्शब्दः, अपि तु संख्यार्थे चतुर्षु कपालेषु चत्वारि कपालाः वर्तन्ते, तेषु संस्कृतमिदम् इत्यर्थः। तत्र चतुर्वारम् इति अर्थः नास्ति, तथा च तत्र कृत्वोर्थः नास्ति, परन्तु अत्रापि विकल्पेन षत्वं स्यात्। तन्निवारणार्थं कृत्वोर्थे इत्युक्तम्। अर्थात् चतुर् इति शब्दस्यैव अयं विशेषणं विशेषतः। अतः कृत्वोर्थे इत्युक्तत्वात् अत्र कृत्वोर्थे नास्ति, अतः अत्र षत्वं भवति। भोः यद्यपि अत्र द्विः एवं त्रिः इत्यादिषु इदुदुपदस्य इति सूत्रेणैव भवति खलु इत्युक्ते तत्र सुच् इति प्रत्ययः, अत्र तावत् इदुदुपदस्य च अप्रत्ययस्य इत्युक्तवन्तः।
अप्रत्ययस्य इत्युक्तत्वात् अत्र अनेन सूत्रेण इदुदुपदस्य इति सूत्रेण न भवति, अतः अनेन सूत्रेण उक्तं वर्तते षत्वम् इति। भोः तर्हि चतुर् इति शब्दस्य तावत् इदुदुपदस्य इत्यनेनैव भवति खलु। चतुष्कपालः इत्यत्र भवति चेत् तद्वत् अन्यत्रापि द्विः चतुष्करोति इत्यवस्थायां चतुष्करोति इति रूपं स्यात्। अतः तेनैव षत्वे प्राप्ते किमर्थम् इदम् इति चेत् कृत्वोर्थे विकल्पतया भवति अनेन सूत्रेण, तत्र तावत् किमुक्तवन्तः नित्यतया उक्तवन्तः, अतः तत्र नित्यतया उक्तम् अनेन सूत्रेण विकल्पः क्रियते इत्यभिप्रायः। अवगतं वा भोः? रूपद्वयं भवति इत्यभिप्रायः। अवगतं वा? हाँ, भवतु। अद्यालं श्वः कुर्मः। श्वः रामनवमी वर्तते। किं भवति वा तत्र कार्यान्तरं विद्यते वा? श्वः